श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् 11 सर्गः। ततो निपतितां तारां च्युतां तारामिव अम्बरा शनैः आश्वासयामास हनुमान् हरियूतपः। गुणदोषकृतं जन्तुः स्वकर्मफलकेतुकम् अव्यग्रह तदवाप्नोति सर्वं प्रेत्य शुभाशुभं। शोच्याशोचसिकं शोच्यं दीनं दीनाम् अनुकम्पसे कश्च कस्य अनुशोच्यो अस्ति देहे अस्मिन् बुद्बुदोपमे। अंगदस्तु कुमारो अयं द्रष्टव्यः जीवपुत्रयः आयत्यां च विधेयानि समर्थानि अस्य चिन्तय। जानासि अनित्यताम् एवं भूतानाम् गतिं तस्मात् शुभं हि कर्तव्यं पण्डिते न इह लौकिकं। यस्मिन् हरिसहस्राणि शतानि नियुतानि च वर्तयन्ति कृत आशानि सो अयं दृष्टान्तम् आगतः। यदायं न्यायदृष्टार्थः सामधानक्षमापरः गतः धर्मजितां भूमिं न येनं शोचितुमर्हसि। सर्वे च हरिशार्दूलाः पुत्रश्च अयं तव अङ्गदः हरिऋक्षपतिराज्यं च त्वत्सनाथम् अनिन्दिते। तौ इमौ शोकसन्तप्तौ शनैः प्रेरय भामिनी त्वया परिगृहीतः अयम् अङ्गदः शास्तो मेदिनी। सन्ततिश्च यथा दृष्टा कृत्यं यच्चापि साम्प्रतं राज्ञः तत्क्रियतां सर्वं येष कालस्य निश्चयः। संस्कार्यः हरिराजस्तु अङ्गदश्च अभिषिच्यतां सिंहासनगतं पुत्रं पश्यन्ति शान्तिम् एष्यसि। सा तस्य वचनं श्रुत्वा भर्तृव्यसनपीडिता अब्रवीत् उत्तरं तारा हनुमन्तम् अवस्थितम्। अङ्गदप्रतिरूपाणां पुत्राणां एकतः शतं हतस्य आप्यस्य वीरस्य गात्रसंश्लेषणं वरम्। न च अहं हरिराज्यस्य प्रभवामि अङ्गदस्य वा पितृव्यः तस्य सुग्रीवः सर्वकार्येषु अनन्तरः। न हि एषा बुद्धिः आस्तेया हनुमन् अङ्गदं प्रति पिता हि बन्धुः पुत्रस्य न माता हरिसत्तम। न हि मम हरिराजसंश्रयात् क्षमतरम् अस्ति परत्र च इह वा अभिमुखहत वीरसेवितं शयनम् इदं मम सेवितुं क्षमम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 11 सर्गः। सीतारामाभ्यां नमः। 12 सर्गः। वीक्षमाणस्तु मन्द असुः सर्वतो मन्दम् उच्छ्वसन् आदौ एव तु सुग्रीवं ददर्श अनुजम् अग्रतः। तं प्राप्त विजयं वाली सुग्रीवं प्लवगेश्वरम् आभाष्य व्यक्तया वाचा सस्नेहमिदमब्रवीत्। सुग्रीवदोषेण न मां गन्तुमर्हसि किल्बिषात् कृष्यमाणं भविष्येण बुद्धिमोहेन मां बलात्। युगपद्विहितं तात न मन्ये सुखमावयोः सौहार्दं भ्रातृयुक्तं हि तदिदं जातमन्यता। प्रतिपद्य त्वम् अद्य एव राज्यमेषामनकसां मामपि अद्य एव गच्छन्तं विद्धि वैवस्वतच्छयम्। जीवितं च हि राज्यं च श्रियं च विपुलां तथा प्रजहामि एष वै तूर्णम् अहं च अगर्हितं यशः। अस्यां तु अहम् अवस्थायां वीर वक्ष्यामि यद्वचः। यद्यपि असुकरं राजन् कर्तुमेव त्वम् अर्हसि सुखार्हं सुखसमृद्धं बालं येनम् अबालिशं बाष्पपूर्णसुखं पश्य भूमौ पतितम् अङ्गदं। मम प्राणैः प्रियतरं पुत्रम् इव उरसं मया हीनम् अहीनार्थं सर्वतः परिपालय। त्वमपि अस्य पिता दाता परित्राता च सर्वशः भयेषु अभयदः चैव यथा अहं प्लवगेश्वर। एष तारात्मजः श्रीमान् त्वया तुल्यपराक्रमः रक्षसां च वदे तेषाम् अग्रतस्ते भविष्यति। अनुरूपाणि कर्माणि विक्रम्य बलवान् रणे करिष्यति एष तारेयः तेजस्वी तरुण अङ्गदः। सुशेषणदुहिता च इयम् अर्थसूक्ष्मविनिश्चये औत्पातिके च विविधे सर्वतः परिनिष्ठिता। एषा साधु इति ब्रूयात् कार्यं तन्मुक्तसंशयं न हि तारामथं किञ्चित् अन्यथा परिवर्तते। राघवस्य च ते कार्यं कर्तव्यम् अविशङ्कया स्याद् अधर्मः हि अकरणे त्वां च हिंस्यात् अमानितः। इमां च मालाम् आदत्स्व दिव्यां सुग्रीवकाञ्चनी उदारा श्रीः स्थिता हि अस्यां
प्रजह्यात् मृते मयि इत्येवमुक्तः सुग्रीवः वालिना भ्रातृसौहृदात् हर्षं त्यक्त्वा पुनर्दीनः ग्रहग्रस्त इव उडुराट् तद् वालिवचनात् शान्तः कुर्वन् युक्तम् अतन्द्रितः जग्राह सः अभ्यनुज्ञातः मालां तां चैव काञ्चिनीं तां मालां काञ्चनीं दत्त्वा दृष्ट्वा चैव आत्मजं स्थितं संसिद्धः प्रेत्य भावाय स्नेहात् अङ्गदमब्रवीत् देशकालौ भजस्व अद्य क्षममाणः प्रिया प्रिये सुखदुःखसहः काले सुग्रीववशगः भव यथा हि त्वं महाभागो लालितः सततं मया न तथा वर्तमानं त्वां सुग्रीवः बहु मन्यते न अस्य अमित्रैः गतं गच्छेः मा शत्रुभिः अरिन्दमः भर्तुः अर्थपरः दान्तः सुग्रीववशगः भव न च अतिप्रणयः कार्यः कर्तव्यो प्रणयश्चते उभयं हि महादोषं तस्मात् अन्तरदृक् भव इत्युक्त्वा अथ विवृत्ताक्षः शरसम्पीडितः भृशं विवृतैः दशनैः भीमैः बभूव उत्क्रान्तजीवितः ततो विचुक्रुषुः तत्र वानराहतयूतपाः परिदेवयमानाः ते सर्वे प्लवगसत्तमाः किष्किन्धा हि अद्य शून्या च स्वर्गते वानरेश्वरे उद्यानानि च शून्यानि पर्वताः काननानि च हते प्लवगशार्दूले निष्प्रभा वानराः कृताः यस्य वेगेन महता काननानि वनानि च पुष्पवोगेन अनुबध्यन्ते करिष्यति तद् अद्य कः येन दत्तं महद्युद्धं गन्धर्वस्य महात्मनः गोलभस्य महाबाहोः 10 वर्षाणि 5 च नैव रात्रौ न दिवसे तद् युद्धम् उपशाम्यति ततः 16मे वर्षे गोलभः विनिपातितः तं हत्वा दुर्विनीतं तो वाळीदं शकरालवान् सर्व अभयङ्करः अस्माकं कथं एष निपातितः हते तु वीरे प्लवगाधिपे तदा प्लवङ्गमाः तत्र न शर्मलेभिरे वनेचराः सिंहयुते महावने यथा हि गावः निगते गवां पतौ ततस्तु तारा व्यसन अर्णवप्लुता मृतस्य भर्तुः वदनं समीक्ष्य सा जगाम भूमिं परिरभ्य वालिनं महाद्रुमं छिन्नमिव आश्रिता लता इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 22 सर्गः सीतारामाभ्यां नमः 23 सर्गः ततः सम् उपजिग्रन्ति कपिराजस्य तन्मुखं पतिं लोकश्रुता तारामृतं वचनमब्रवीत् शेषे त्वं विषमे दुःखम् अकृत्वा वचनं मम उपलोपचिते वीराजु दुःखे वसुधातले मत्तः प्रियतरा नूनं वानरेन्द्र महीतव शेषे हि तां परिष्वज्य मां च न प्रतिभाषसे सुग्रीवस्य वशं प्राप्तः विधिः एष भवति अहो सुग्रीव एव विक्रान्तः वीर साहसिकप्रिय ऋक्षवानरमुख्याः त्वां बलिनं पर्युपासते तेषां विलपितं कृष्टम् अङ्गदस्य च शोचतः मम च इमा गिरः कृत्वा किं त्वं न प्रतिबुध्यसे इदं तद्वीरशयनं तत्र शेषे हतो युधि शायिता निरता यत्र त्वया एव रिपवः पुरा विशुद्धसत्त्वा अभिजन प्रिययुद्ध मम प्रिय माम् अनाथां विहाय एकां गतः त्वम् असि मानध शूरायन प्रदातव्या कन्या खलु विपश्चिता शूरभार्यां हतां पश्य सद्यः मां विधवां कृताम् अवभग्नश्च मे मानः भग्ना मे शाश्वती गतिः अगाधे च निमग्नास्मि विपुले शोकसागरे अश्मसारमयं नूनं इदं मे हृदयं दृढं भर्तारं निगतं दृष्ट्वा यन्न अद्य शतता कृतं सह सुहृच्छैव च भर्ता च प्रकृत्या च मम प्रियः प्रहारे च पराक्रान्तः शूरः पञ्चत्वमागतः पतिहीना तु या नारी कामं भवतु पुत्रिणी धनधान्य समृद्धा अपि विधवा इति उच्यते जनैः स्वगात्रप्रभवे वीरशेषे रुधिरमण्डले कृमिरागपरिस्तोमे स्वकीये शयने यथा रेणुशोणितसंवीतं गात्रं तव समन्ततः
परिरब्धुं न शक्नोमि भुजाभ्यां प्लवगर्षभ कृतकृत्यो अद्य सुग्रीवः वैरे अस्मिन् अतिदारुणे यस्य रामविमुक्तेन हृतं एकैषुना भयं शरेण हृदि लग्नेन गात्रसंस्पर्शेन तव वार्यामि त्वां निरीक्षन्ति त्वयि पञ्चत्वमागते उद्बर्ह शरं नीलः तस्य गात्रगतं तदा गिरिगह्वरं संलीनं दीप्तम् आशीविषं यथा तस्य निष्कृष्यमाणस्य बाणस्यापि बभौद्युतिः अस्तक समृद्ध रश्मेः दिनकरात् इव पेतुः शतजदारास्तु तृणेभ्यः तस्य सर्वशः ताम्रगैरिकसम्पृक्ता धारा इव दरादरात् अवकीर्णं विमार्जन्तीं भर्तारं रणरेणुना अस्रैः नयनजैः शूरं शिशे च अस्त्रसम् आहतं रुधिर उच्छिप्त सर्वांगं दृष्ट्वा विनिहतं पथिम् उवाच तारा पिङ्गाक्षं पुत्रम् अङ्गदमङ्गना अवस्थां पश्चिमां पश्य पितुः पुत्र सुदारुणा संप्रसक्तस्य वैरस्य गतो अन्तः पापकर्मणा बालसूर्य उज्ज्वलतनुं प्रयातं यमसादनम् अभिवादय राजानं पितरं पुत्रमानदम् एवमुक्तः समुत्थाय जग्राह चरणौ पितुः भुजाभ्यां पीनवृत्ताभ्याम् अङ्गदः अहम् इति ब्रुवन् अभिवादयमानं त्वाम् अङ्गदं त्वं यथा पुरा दीर्घायुः भव पुत्र इति किमर्थं न अभिभाषसे अहं पुत्रसहाया त्वाम् उपासे गतचेतनं सिंहेन पातितं सद्यः गौः सवत्सा इव गोवृषम् इष्ट्वा सङ्ग्रामयज्ञेन रामप्रहरण अम्बसा तस्मिन् अवभृते स्नातः कथं पत्न्या मया विना या दत्ता देवराजेन तव तुष्टेन संयुगे शातकौम्बीं प्रियां मालां तां ते पश्यामि न इह किं राज्यश्रीः न जहाति त्वां गत असुम् अपि मानद सूर्यस्य आवर्तमानस्य शैलराजम् इव प्रभा न मे वचः पत्यम् इदं त्वया कृतं न च अस्मि शक्ता हि निवारणे तव हृतासो पुत्रा अस्मि हतेन संयुगे सह त्वया श्रीः विजहाति मामपि इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 23 सर्गः सीतारामाभ्यां नमः 24 सर्गः तामाशु वेगेन दुरासदेन तु अभिप्लुतां शोकमहार्णवेन पश्यन् सदा वालि अनुजः तरस्वी भ्रातुः वदेन अप्रतिमेन तेपे स बाष्पूर्णेन मुखेन पश्यन् क्षणेन निर्विण्णमना मनस्वी जगाम रामस्य शनैः समीपं वृत्यैः वृतः परिदूयमानः स तं समासाद्य गृहीतचापं मुदात् तम् आशीविष तुल्यबाणं यशस्विनं लक्षणलक्षित अङ्गम् अवस्थितं राघवम् इति उवाच यथा प्रतिज्ञातम् इदं नरेन्द्र कृतं त्वया दुष्टफलं च कर्म मम अद्य भोगेषु नरेन्द्रसूनो मनोनिवृत्तं हतजीवितेन अस्यां महिष्यां तु भृशं रुदत्यां पुरे अतिविक्रोशति दुःखतप्ते हते नृपे संशयिते अङ्गदे च न रामराज्ये रमते मनो मे क्रोधातमशात् अतिविप्रदर्शात् भ्रातुः वदः मे अनुमतः पुरस्तात् हते तु इदानीं हरियूतपे अस्मिन् सुतीक्ष्णम् इक्ष्वाकुवर प्रतप्स्ये श्रेयो अद्य मन्ये मम शैलमुख्ये तस्मिन् हि वासः चिरं ऋष्यमुखे यथा तथा वर्तयतः स्ववृत्या न इमं निहत्य त्रिदिवस्य लाभः न त्वां जिगांसामि चर इति मयन्माम् अयं महात्मा मतिमान् उवाच तस्य एव तद्रामवचो अनुरूपम् इदं वचः कर्म च मे अनुरूपं भ्राता कथं नाम महागुणस्य भ्रातुः वदं राम विरोचयेत राज्यस्य दुःखस्य च वीरसारम् विचिन्तयन् कामपुरस्कृतोऽपि वदो हि मे मतः न आसीत् स्वमाहात्म्यव्यतिक्रमात् मम आसीत् बुद्धिः दौरात्म्यात्
प्राणहारी व्यतिक्रमः द्रुमशाकौ अभग्नो अहं मुहूर्तं परिनिष्ठनन् सान्त्वयित्वा तु अनेन उक्तः न पुनः कर्तुमर्हसि भ्रातृत्वम् आर्यभावश्च धर्मश्च अनेन रक्षितः मया क्रोधश्च कामश्च कपित्वं च प्रदर्शितम् अचिन्तनीयं परिवर्जनीयम् अनीप्सनीयं अनवेक्षणीयं प्राप्तोऽस्मि पाप्मानम् इदं वयस्य भ्रातृवदात् त्वाष्ट्रवदात् इव इन्द्रः पाप्मानमिन्द्रस्य महीजलं च वृक्षाश्च कामं जगृहुः श्रियश्च को नाम पाप्मानमिमं सहेत शाकामृगस्य प्रतिपत्तुमिच्छेत् न अर्हामि सम्मानमिमं प्रजानं न यौवराज्यं कुत एव राज्यम् अधर्मयुक्तं कुलनाशयुक्तं एवं विधं राघव कर्म कृत्वा पापस्य कर्तास्मि विगर्हितस्य क्षुद्रस्य लोक अपकृतस्य लोके शोको महान् माम् अभिवर्तिते अयं वृष्टेः यथा निम्नम् इव अम्बुवेगः सोदर्यगात अपरगात्रवाळः सन्तापहस्ताक्षि शिरो विषाणः येनोमयः मामभिहन्ति हस्ति दृप्तः नदीकूलम् इव प्रवृद्धः अहं बत इदं निर्वर अविषह्यं निवर्तते मे हृदि साधुवृत्तम् अग्नौ विवर्णं परितप्यमानं किट्ठं यथा राघवजातरूपं महाबलानां हरियूतपानाम् इदं कुलं राघवमन्निमित्तम् अस्य अङ्गदस्य अपि च शोकतापात् अर्धस्थितप्राणम् इतीव मन्ये सुतः सुलभ्यः सुजनः सुवश्यः कुतः तु पुत्रः सदृशो अङ्गदेन न चापि विद्येत स वीरदेशः यस्मिन् भवेत् सोदरसन्निकर्षः अद्य अङ्गदः वीरवरः जीवेत माता परिपालनार्थं विना तु पुत्रं परितापदीना सा नैव जीवेति इति निश्चितं मे सोऽहं प्रवक्ष्यामि अतिदीप्तमग्निं भ्रात्रा च पुत्रेण च सख्यमिच्छन् इमे विचेष्यन्ति हरिप्रवीराः सीतां निदेशे परिवर्तमानाः कृष्णं तु ते सेत्स्यति कार्यमेतत् मयि अपि अतीते मनुजेन्द्रपुत्र कुलस्य हन्तारमजीवन अर्हं राम अनुजानीहि कृत आगसं माम् इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचः वालिजगन्यजस्य सञ्जातबाष्पः परवीरहन्ता रामो मुहूर्तं विमना बभूव तस्मिन् क्षणे अभीक्ष्णमवेक्ष्यमाणः क्षितिक्षमावान् भुवनस्य गोप्ता रामः रुदन्तीं व्यसने निमग्नां समुत्सुकः सोऽथ ददर्श तारां तां चारुनेत्रां कपिसिंहनाथां पतिं समाश्लिष्य तदा शयानाम् उत्थापयामासुः अधीनसत्त्वां मन्त्रिप्रधानाः कपिराजपत्नीं सा विस्फुरन्ती परिरभ्यमाना भर्तुः समीपात् अपनीयमाना ददर्श रामं शरचापपाणिं स्वतेजसा सूर्यमिव ज्वलन्तं सुसंवृत्तं पार्थिवलक्षणैश्च तं चारुनेत्रं मृगशावनेत्रा अदृष्टपूर्वं पुरुषप्रधानम् अयं स काकुस्थ इति प्रजज्ञे तस्य इन्द्रकल्पस्य दुरासदस्य महानुभावस्य समीपमार्या आर्ता अतितूर्णं व्यसनं प्रपन्ना जगामतारा परिविह्वलन्ती तं सा समासाद्य विशुद्धसत्त्वं शोकेन सम्भ्रान्त शरीरभावा मनस्विनी वाक्यमुवाच तारा रामं रण उत्कर्षण लब्धलक्ष्यं त्वम् अप्रमेयश्च दुरासदश्च जितेन्द्रियश्च उत्तमधर्मकश्च अक्षीणकीर्तिश्च विचक्षणश्च क्षितिक्षमावान् क्षतज उपमच्छः त्वम् आत्थबाणासनबाणपाणिः महाबलः संहनन उपपन्नः मनुष्यदेह अभ्युदयं विहाय
दिव्येन देह अभ्युदयेन युक्तः येनैव बाणेन हतप्रियो मे तेनैव बाणेन हि मां जहीहि हतागमिष्यामि समीपमस्य न मां विना वीररमेतवाली स्वर्गे अपि पद्म अमलपत्रनेत्र समेत्य सम्प्रेक्ष्य च माम् अपृश्यन् न हि एष उच्च अवच ताम्रचूडा विचित्रवेश अप्सरसः अभिजिष्यथ स्वर्गे अपि शोकं च विवर्णतां च माया विना प्राप्स्यति वीरवाली रम्ये नगेन्द्रस्य तटावकाशे विदेहकन्यारहितः यथा त्वं वेतन्तावद्वनिताविहीनः प्राप्नोति दुःखं पुरुषः कुमारः तत्त्वं प्रजानन् जहि मां न वाली दुःखं मम अदर्शनजं भजेत यच्चापि मन्येत भवान् महात्मा स्त्रीघातदोषास्तु भवेत् न मह्यम् आत्मा इयम् अस्य इति हि मां जहि त्वं न स्त्रीवधः स्यात् मनुजेन्द्रपुत्र शास्त्रप्रयोगात् विविधाश्च वेदात् अनन्यरूपाः पुरुषस्य दाराः दारप्रदानात् हि न दानम् अन्यत् प्रदृश्यते ज्ञानवतां हि लोके त्वं चापि मां तस्य मम प्रियस्य प्रदास्यसे धर्मम् अवेक्ष्य वीर अनेन दानेन न लप्स्यसे त्वम् अधर्मयोगं मम गाथात् आर्ताम् अनाथाम् अपनीयमानाम् एवं गतां न अर्हसि माम् अहन्तुम् अहं हि मातङ्गविलासगामिना प्लवङ्गमानां ऋषभेण धीमता विना वरार्ह उत्तम हेममालिना चिरं न शक्ष्यामि नरेन्द्र जीवितुम् इत्येव मुक्तस्तु विभुः महात्मा तारां समाश्वास्य हितं बभाषे मा वीरभार्ये विमतिं कुरुष्व लोको हि सर्वः विहितो विधात्रा तं चैव सर्वं सुखदुःखयोगं लोकः अब्रवीत् तेन कृतं विधात्रा त्रयोऽपि लोकाः विहितं विधानं न अतिक्रमन्ते वशगा हि यस्तस्य प्रीतिं परां प्राप्स्यसि तां तथैव पुत्रश्च ते प्राप्स्यति यौवराज्यं दात्रा विधानं विहितं तथैव न शूरपत्न्यः परिदेवयन्ति आश्वासिता तेन महात्मना तु प्रभावयुक्तेन परन्तपेन सा वीरपत्नी ध्वनतामुखेन सुवेशरूपा विररामतारा इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 14 सर्गः सीतारामाभ्यां नमः। 15 सर्गः स सुग्रीवं च तारां च स अंगदं सह लक्ष्मणः समानशोकः काकुत्स्थः सान्त्वयन् इदमब्रवीत् न शोकपरितापेन श्रेयसा युज्यते मृतः यद् अत्र अनन्तरं कार्यं तत् समादातुम् अर्हत लोकवृत्तम् अनुष्ठेयं कृतं बाष्पमोक्षणं न कालात् उत्तरं किञ्चित् कर्म शक्यम् उपासितुं नियतिः कारणं लोके नियतिः कर्मसाधनं नियतिः सर्वभूतानां नियोगेषु इह कारणं न कर्ता कस्यचित् कश्चित् न नियोगे न अपि च ईश्वरः स्वभावे वर्तते लोकः तस्य कालः परायणं न कालः कालमत्येति न कालः परिहीयते स्वभावं च समासाद्य न कश्चित् अतिवर्तते न कालस्य अस्ति बन्धुत्वं न हेतुः न पराक्रमः न मित्रज्ञातिसम्बन्धः कारणं न आत्मनः वशः किं तु कालपरिणामः द्रष्टव्यः साधु पश्यतां धर्मश्च अर्थश्च कामश्च कालक्रमसमाहिताः इतः स्वां प्रकृतिं वाली गतः प्राप्तः क्रियाफलं सामधान अर्थसंयोगैः पवित्रं प्लवगेश्वरः स्वधर्मस्य च संयोगात् जितः तेन महात्मना स्वर्गः परिगृहीतश्च प्राणान् अपरिरक्षिता एषा वै नियतिः श्रेष्ठा यां गतः हरियूतपः तदलं परितापेन प्राप्तकालम् उपास्यतां वचनान्ते तु रामस्य लक्ष्मणः परवीरः अवदत् प्रश्रितं वाक्यं सुग्रीवं गतचेतसं कुरु त्वम् अस्य सुग्रीव प्रेतकार्यम् अनन्तरं तारा अंगद आभ्यां सहितः वालिनो दहनं प्रति सम् आज्ञापय काष्ठानि शुष्कानि च बहूनि च चन्दनानि च दिव्यानि वाली संस्कारकारणात् सम् आश्वासय दीनं त्वम् अंगदं दीनचेतसं
माभोः बालिश बुद्धिस्त्वं त्वद् अधीनम् इदं पुरम् अङ्गदस्तु आनयेत् माल्यं वस्त्राणि विविधानि च घृतं तैलम् अथो गन्धान् यच्च अत्र अनन्तरं त्वं तार शिबिकां शीघ्रम् आदाय आगच्छ सम्भ्रमात् त्वरा गुणवती युक्ता हि अस्मिन् काले विशेषतः सञ्जीवन्तु प्लवगाः शिबिकावाहन उचिताः समर्थाः बलिनश्चैव निर्हरिष्यन्ति वालिनम् एवमुक्त्वा तु सुग्रीवं सुमित्रानन्दवर्धनः तस्थौ भ्रातृसमीपस्थः लक्ष्मणः परवीरः लक्ष्मणस्य वचः श्रुत्वा तारः सम्भ्रान्तमानसः प्रविवेश गुहां शीघ्रं शिबिका आसक्तमानसः आदाय शिबिकां तारः स तु पर्यापतत् पुनः वानरैः उह्यमानां तां शूरैः ऊरुदहन उद्वहन उचितैः दिव्यां भद्रासनयुतां शिबिकां स्यन्दनोपमां पक्षिकर्मभिः आचित्रां द्रुमकर्म विभूषिताम् आचितां चित्रपत्तिभिः सुनिविष्टां समन्ततः विमानम् इव सिद्धानां जालवातायनयुतां सुनियुक्तां विशालां च सुकृतां शिल्पिभिः कृतां दारुपर्वतक उपेतां चारुकर्म परिष्कृतां वराभरणहारैश्च चित्रमाल्या उपशोभितां गुहगहन सञ्चन्नां रक्तचन्दनभूषितां पुष्पोगैः अभिच्छन्नां पद्ममालाभिरेव च तरुण आदित्यवर्णाभिः भ्राजमानाभिः आवृताम् ईदृशीं शिबिकां दृष्ट्वा रामः लक्ष्मणमब्रवीत् क्षिप्रं विनीयतां वाली प्रेतकार्यं विधीयतां ततो वालिनमुद्यम्य सुग्रीवः शिबिकां तदा आरोपयत विक्रोशन् अङ्गदेन सहैवतो आरोप्य शिबिकां चैव वालिनं गतजीवितम् अलङ्कारैश्च त्रिविधैः माल्यैर्वस्त्रैश्च भूषितम् आज्ञापयत् तदा राजा सुग्रीवः प्लवगेश्वरः और्ध्वदेहिकमार्यस्य क्रियतामनुकूलतः विश्राणयन्तः रत्नानि विविधानि बहूनि च अग्रतः प्लवगाः यान्तु शिबिका तदनन्तरं राज्ञां रुद्धिविशेषा हि दृश्यन्ते भुवि यादृशाः तादृशैरिह कुर्वन्तु वानराः भर्तुसत्क्रियां तादृशं वालिनः क्षिप्रं प्राकुर्वन् और्ध्वदेहिकम् अङ्गदं परिरभ्य आशु तारा प्रभृतयः तदा क्रोशन्तः प्रययुः सर्वे वानराः हतबान्धवाः ततः प्रणिहिताः सर्वाः वानर्यः अस्य वशानुगाः चुक्रुषुः वीर इति भूयः क्रोशन्तीताः प्रियं तारा प्रभृतयः सर्वाः वानर्यः हतबान्धवाः अनुजग्मुश्च भर्तारं क्रोशन्त्यः करुणस्वनाः तासां रुदितशब्देन वानरीणां वनान्तरे वनानि गिरयश्चैव विक्रोशन्तीव सर्वतः पुलिने गिरिनद्यास्तु विविक्ते जलसंवृते चितां चक्रुः बहवः वानराः वनचारिणः अवरोप्य ततः स्कन्धात् शिबिकां वानरोत्तमाः तस्तुः एकान्तमाश्रित्य सर्वे शोकपरायणाः ततः तारापतिं दृष्ट्वा शिबिकातलशायिनम् आरोप्य अङ्के शिरः तस्य विललापसु दुःखिता हा वानर महाराज हा नाथ मम वत्सल हा महार्ह महाबाहो हा मम प्रिय पश्य मां जनं न पश्यसि इमं त्वं कस्मात् शोक अभिपीडितं प्रहृष्टं इह ते वक्त्रं गत असोः अपि मानद अस्त अर्कसमवर्णं च दृश्यते जीवतो यथा एष त्वां रामरूपेण कालः कर्षति वानर येन स्म विधमाः सर्वाः कृताः एकैषुनारणे इमाः ताः तव राजेन्द्र वानर्यः अप्लवगाः तव पादैः विकृष्टम् अध्वानम् आगताः किं न बुध्यसे तव इष्टादनो च ये एव इमाः भार्याश्चन्द्रनिबाणनाः इदानीं न इच्छसे कस्मात् सुग्रीवं प्लवगेश्वर एते हि सचिवाः राजन् तारा प्रभृतयः तव पुरवासि जनश्च अयं परिवार्य विषीदति विसर्जय येनान् सचिवान् यथा पुरम् अरिन्दम ततः क्रीडामहे सर्वा वनेषु मदन उत्कटाः
एवं विलपतीं तारां परिवृताम् उत्थापयन्ति स्म तदा वानर्यः शोककर्षिताः सुग्रीवेण ततः सार्धं सह अङ्गदः पितरं रुदन् चितामारोपयामास शोकेन विप्लुत इन्द्रियः ततो अग्निं विधिवद्दत्वा सह अपसव्यं चकारः पितरं दीर्घमध्वानं प्रस्थितं व्याकुल इन्द्रियः संस्कृत्य वालिनं तं तु विधिवत् प्लवगर्षभाः आजग्मुः उदकं कर्तुं नदीं शुभजलां शिवां ततस्ते सहिताः तत्र हि अङ्गदं स्थाप्य च अग्रतः सुग्रीवतारासहिताः शिशिचुः वानरास्जलं सुग्रीवेण एव दीनेन दीनः भूत्वा महाबलः समानशोकः काकुत्स्थः प्रेतकार्याणि अकारयन् ततो अथ तं वालिनम् अग्रय पौरुषं प्रकाशम् इक्ष्वाकुवरे वर इषुना हतं प्रदीप्य दीप्ताग्निसम ओजसं तदा स लक्ष्मणं रामम् उपेयुवान् हरिः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 25 सर्गः सीतारामाभ्यां नमः। 26 सर्गः ततः शोकाभिसन्तप्तं सुग्रीवं क्लिन्नवाससं शाखामृगं महामात्राः परिवार्य उपतस्थिरे अभिगम्य महाबाहुं राममक्लिष्टकारिणं स्थिताः प्राञ्जलयः सर्वे पितामहम् इव ऋषयः ततः काञ्चन शैलाभः तरुण अर्कनिबाननः ब्रवीत् प्राञ्जलिर्वाक्यं हनुमान् मारुतात्मजः भवत्प्रसादात् काकुत्स्थ पितृपैतामहं महत् वानरेणां सुदंष्ट्राणां सम्पन्न बलशालिनां महात्मनां सुदुष्प्रापं प्राप्तं राज्यमिदं प्रभो भवता सम् अनुज्ञातः प्रविश्य नगरं शुभं संविधास्यति कार्याणि सर्वाणि सुहृद्गणः स्नातो अयं विविधैः गन्धर्वैः ओषधैश्च यथाविधि अर्चयिष्यति माल्यैश्च रत्नैश्च त्वां विशेषतः इमां गिरिगुहां रम्याम् अभिगन्तुं त्वम् अर्हसि कुरुष्व स्वामि सम्बन्धं वानरान् सम्प्रहर्षय एवमुक्तः हनुमता राघव परवीरः प्रत्युवाच हनुमन्तं बुद्धिमान् वाक्यकोविदः 14 समाः सौम्य ग्रामं वा यदि वा पुरं न प्रवेक्ष्यामि हनुमन् पितृनिदेशपालकः सुसमृद्धां गुहां दिव्यां सुग्रीवः वानरषभः प्रविष्टः विधिवद्वीरः क्षिप्रं राज्ये अभिषिच्यताम् एवमुक्त्वा हनुमन्तं रामः सुग्रीवम् अब्रवीत् वृतज्ञः वृतसम्पन्नम् उदारबलविक्रमम् इमम् अपि अङ्गदं वीरं यौवराज्ये अभिषेचय ज्येष्ठस्य हि सुतः ज्येष्ठः सदृशः विक्रमेण च अङ्गदः अयम् अधीनात्मा यौवराज्यस्य भाजनं पूर्वो अयं वार्षिकः मासः श्रावणसलिलागमः प्रवृत्ताः सौम्य 4 मासा वार्षिकः संहिताः न अयम् उद्योगसमयः प्रविश त्वं पुरीं शुभाम् अस्मिन् वत्स्यामि अहं सौम्य पर्वते सकलक्ष्मणः इयं गिरिगुहा रम्या विशाला युक्तमारुता प्रभूतसलिला सौम्य प्रभूतकमल उत्पला कार्तिके सम् अनुप्राप्ते त्वं रावणवदे यथ एष नः समयः सौम्य प्रविश त्वं स्वम् आलयम् अभिषिञ्चस्व राज्ये च सुहृदः सम्प्रहर्षय इति राम अभ्यनुज्ञातः सुग्रीवः वानरषभः प्रविवेशपुरीं रम्यां किष्किन्धां वालिपालितां तं वानरसहस्राणि प्रविष्टं वानरेश्वरम् अभिवार्य प्रविष्टानि सर्वतः प्लवगेश्वरं ततः प्रकृतयः सर्वाः दृष्ट्वा हरिगणेश्वरं प्रणम्य मूर्ध्ना पतिता वसुधायां समाहिताः सुग्रीवः प्रकृतिः सर्वाः सम्भाष्य उत्थाय वीर्यवान् भ्रातुः अन्तःपुरं सौम्यं प्रविवेश महाबलः प्रविष्ट स भीम विक्रान्तं सुग्रीवं वानरषभम् अभ्यषिञ्चन्त सुहृदः सहस्राक्षम् इव अमराः तस्य पाण्डुरम् आजगृहु छत्रं हेमपरिष्कृतं शुक्ले च वाल्यवालव्यजने हेमदण्डे यशस्करे तथा रत्नानि सर्वाणि सर्वबीज औषधानि च क्षीराणां च वृक्षाणां प्ररोहान् कुसुमानि च शुक्लानि चैव वस्त्राणि श्वेतं चैव अनुलेपनं सुगन्धीनि च माल्यानि स्थलजानि अम्बुजानि च चन्दनानि च दिव्यानि गन्धांश्च विविधान् बहून् अक्षतं जातरूपं च प्रियङ्गुं मधुसर्पिषी दधि चर्म च वैयाग्रं परार्ध्य चापि उपानहौ
समालम्बनमाधाय गौरोचनं मनःशिलाम् आजग्मुः तत्र मुदिताः वराः कन्याश्च षोडश ततस्ते वानरश्रेष्ठम् अभिषेक्तुं यथाविधि रत्नैः वस्त्रैश्च भक्ष्यैश्च तोषयित्वा द्विजऋषभान् ततः कुशपरिस्तीर्णं समिद्धं जातवेदसं मन्त्रपूतेन हविषा हुत्वा मन्त्रविदो जनाः ततो हेमं प्रतिष्ठाने वर आस्थरण संवृते प्रसादशिखरे रम्ये चित्रमाल्या उपशोभिते प्राङ्मुखं विधिवत् मन्त्रैः स्थापयित्वा वर आसने नदीनदेभ्यः संहृत्य तीर्थेभ्यश्च समन्ततः आहृत्य च समुद्रेभ्यः सर्वेभ्यो वानरषभाः अपः कनककुम्भेषु निधाय विमलं जलं शुभैः ऋषभशृङ्गैश्च कलशैश्चैव काञ्चनैः शास्त्रदृष्टेन विधिना महर्षिविहितेन च गजः गवाक्षः गवयः शरभः गन्धमादनः मैन्दश्च दिविदश्चैव हनुमान् जाम्बवांस्तथा अभ्यषिञ्चतः सुग्रीवं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वासवं यथा अभिषिक्ते तु सुग्रीवे सर्वे वानरपुङ्गवाः प्रचुक्रुषुः महात्मानः हृष्टाः शतसहस्रशः रामस्य तु वचकुर्वन् सुग्रीवः वानरेश्वरः अङ्गदं सम्परिष्वज्य यौवराज्ये अभिषेचयत् अङ्गदे च अभिषिक्ते तु च अनुक्रोशाः प्लवङ्गमाः साधु साधु इति सुग्रीवं महात्मानः हि अपूजयन् रामं चैव महात्मानं लक्ष्मणं च पुनः पुनः प्रीताश्च तुष्टुभुः सर्वे तादृशे तत्र वर्तिनी हृष्टपृष्ठजनाकीर्णा पताकाध्वजशोभिता बभूव नगरी रम्या किष्किन्धा गिरिगह्वरे निवेद्य रामाय तदा महात्मने महाभिषेकं कपिवाहिनीपतिः रुमां च भार्यामुपलभ्य वीर्यवान् अमापराज्यं त्रिदशाधिपः यथा इति श्रीमद् राम वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे षड्विंशः सर्गः सीतारामाभ्यां नमः। सप्तविंशः सर्गः अभिषिक्ते तु सुग्रीवे प्रविष्टे वानरे गुहामाजगाम सह भ्रात्रा रामः प्रस्रवणं गिरिं शार्दूलमृगसङ्गुष्टं सिंहैः भीमरवैः वृतं नानागुल्मलतागूढं बहुपादपसङ्कुलं ऋक्षवानरगोपुच्छैः मार्जारैश्च निषेवितं मेघराशिनिभं शैलं नित्यं शुचिकरं शिवं तस्य शैलस्य शिखरे महतीमायतां गुहां प्रत्यगृह्णीतवासार्थं रामः सौमित्रिणा सह कृत्वा च समयं रामः सुग्रीवेण सह अनघः कालयुक्तं महद्वाक्यम् उवाच रघुनन्दनः विनीतं भ्रातरं भ्राता लक्ष्मणं लक्ष्मीवर्धनम् इयं गिरिगुहा रम्या विशाला युक्तमारुता अस्यां वत्स्याम सौमित्रे वर्षरात्रम् अरिन्दम गिरिशृङ्गं गिदं रम्यम् उत्तमं पार्थिवात्मज श्वेताभिः कृष्णताम्राभिः शिलाभिः उपशोभितं नानाधातुसमाकीर्णं नदी धर्धुरसंयुतं विविधैः वृक्षषण्डैश्च चारुचित्रलतायुतं नानाविहगसङ्गुष्टं मयूरवर्णादितं मालतीकुन्दगुल्मैश्च सिन्धुवारे शिरीषकैः कदम्ब अर्जुनसर्जैश्च पुष्पितैरुपशोभितम् इयं च नलिनी रम्या पुल्लपङ्कजमण्डिता न अतिदूरे गुहाया नौ भविष्यति नृपात्मज प्राग् उदक् प्रवणे देशे गुहा साधु भविष्यति पश्चाच्चैव उन्नता सौम्य निवाता इयं भविष्यति गुहद्वारे च सौमित्रे शिला समतला शिवा कृष्णा चैव आयता चैव भिन्न अञ्जनचयोपमा गिरिशृङ्गम् इदं तात पश्य च उत्तरतः शुभं भिन्न अञ्जनचय आकारम् अम्बोदरम् इव उदितं दक्षिणस्यामपि दिशि स्थितं श्वेतम् इव अम्बरं कैलासशिखरप्रख्यं नानाधातु विराजितं प्राचीनवाहिनीं चैव नदीं वृषम् अकर्दमा गुहायाः परतः पश्य त्रिकूटे जाह्नवीमिव चन्दनैः तिलकैः थालैश्च अतिमुक्तकैः पद्मकैः सरलैश्चैव अशोकैश्चैव शोभिता वानरैः तिमिदैश्चैव बकुलैः केतकैरपि हिन्थाळैः वानीरैः तिमिदैश्चैव बकुलैः केतकैरपि हिन्थालैः तिरिशैः नीपैर्वेतसैकृतमालकैः तीरजैः शोभिता भाति नानारूपैः ततस्ततः वसन आभरण उपेता प्रमदा इव अभ्यलङ्कृता शतशः पक्षिशङ्गैश्च
नादनिव विनादिता एकैकम् अनुरक्तैश्च चक्रवाकैः अलङ्कृता पुलिनैः अतिरम्यैश्च हंससारस सेविता प्रहसन्ति इव भाति एषा नानारत्नसमन्विता क्वचित् नीलोत्पलैश्चन्ना भातिः रक्तोत्पलैः क्वचित् आभाति शुक्लैश्च दिव्यैः कुमुदकुङ्कुड्मलैः पारिप्लवशतैः जुष्टा बर्हि क्रौञ्च विनादिता रमणीया नदी सौम्य मुनिसङ्गनिषेविता पश्य चन्दनवृक्षाणां पङ्क्तिः सुरुचिरा इव ककुबानां च दृश्यन्ते मनसा एव उदिताः समम् अहो सुरमणीयो अहो सुरमणीयो अयं देशः शत्रुनिषूदन दृढं रंस्याव सौमित्रे साधु अत्र निवसावहे इतश्च नातिदूरे सा किष्किन्धा चित्रकानना सुग्रीवस्य पुरी रम्या भविष्यति नृपात्मज गीतवादित्रनिर्घोषः श्रूयते जयताम्बर नदतां वानराणां च मृदङ्ग आडम्बरैः सह लब्ध्वा भार्याः कपिवरः प्राप्य राज्यं सुहृद्भृतः ध्रुवं नन्दति सुग्रीवः सम्प्राप्य महतीं श्रियम् इत्युक्त्वा न्यवसत् तत्र राघवः सह लक्ष्मणः बहुदृश्यधरी कुञ्जे तस्मिन् प्रस्रवणे गिरौ सुसुखे हि बहुद्रव्ये तस्मिन् हि धरणीधरे वसतः तस्य स रामस्य रतिः अल्पापि न अभवत् हृतां हि भार्यां स्मरतः प्राणेभ्यो अपि गरीयसी उदय अभ्युदितं दृष्ट्वा शशाङ्कं च विशेषतः आविवेश न तं निद्रा निशासु शयनं गतं तत्समुत्थेन शोकेन बाष्प उपगतचेतनं तं शोचमानं काकुत्स्थं नित्यं शोकपरायणं तुल्यदुःखः अब्रवीद् भ्राता लक्ष्मणो अनुनयं वचः अलं वीर व्यथां गत्वा न त्वं शोचितुमर्हसि शोचतः हि अवसीदन्ति सर्वताः विदितं हि ते सर्व अर्थाः विदितं हि ते भवान् क्रियापरः लोके भवान् देवपरायणः आस्तिकः धर्मशीलश्च व्यवसायी च राघव न हि अव्यवसितः शत्रुं राक्षसं तं विशेषतः समर्थः त्वं रणे हन्तुं विक्रमे जिह्मकारिणं सम् उन्मूलय शोकं त्वं व्यवसायं स्थिरीकुरु ततः स परिवारं तं राक्षसं हन्तुमर्हसि पृथिवीमपि काकुत्स्थ स सागरवन अचलाम् परिवर्तयितुं शक्तः किं पुनः तं हि रावणं शरत्कालं प्रतीक्षस्व प्रावृत्कालो अयमागतः ततः स राष्ट्रं स गणं रावणं तं वदिष्यसि अहं तु खलु ते वीर्यं प्रसुप्तं प्रतिबोधये दीप्तैः आहुतिभिः काले भस्मच्छन्नमिव अनलं लक्ष्मणस्य हि तद्वाक्यं प्रतिपूज्य हितं शुभं राघवः सुहृदं स्निग्धम् इदं वचनम् अब्रवीत् वाच्यं यदनरुक्तेन स्निग्धेन च हितेन च सत्यविक्रमयुक्तेन तदुक्तं लक्ष्मणत्वया एष शोकः परित्यक्तः सर्वकार्य अवसादकः विक्रमेषु अप्रतिगतं तेजः प्रोत्साहयामि अहं शरत्कालं प्रतीक्षिष्ये स्थितो अस्मि वचने तव सुग्रीवस्य नदीनां च प्रसादम् अनुपालयन् उपकारेण वीरस्तु प्रतिकारेण युज्यते अकृतज्ञः अप्रतिकृतः हन्ति सत्त्ववतां मनः तदेव युक्तं प्रणिधाय लक्ष्मणः कृताञ्जलिः तत् प्रतिपूज्य भाषितं उवाच रामं अभिरामदर्शनं प्रदर्शयन् दर्शनम् आत्मनः शुभं यथोक्तमेतत् तव सर्वमीप्सितं नरेन्द्रकर्ता न चिरात् तु वानरः शरत्प्रतीक्षः क्षमतां इमं भवान् जलप्रपातं रिपुनिग्रहे धृतः नियम्य कोपं परिपाल्यतां शरत् क्षमस्व मांसान् चतुरः मया सह वस अचले अस्मिन् मृगराजसेविते संवर्तयन् शत्रुवदे समर्थः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 27 सर्गः सीतारामाभ्यां नमः 28 सर्गः स तदा वालिनं हत्वा सुग्रीवम् अभिषिच्य च वसन् माल्यवतः पृष्ठे रामः लक्ष्मणमब्रवीत् अयं स कालः सम्प्राप्तः समयो अद्य जलागमः सम्पश्य त्वं नभो मेघैः संवृतं गिरिसन्निभैः
नवमासधृतं गर्भं भास्करस्य गभस्तिभिः पीत्वा रसं समुद्राणां द्यौः प्रसूते रसायनं शक्यम् अम्बरमारुह्य मेघसोपानपङ्क्तिभिः कुटज अर्जुनमालाभिः अलङ्कर्तुं दिवाकरः सन्ध्यारोग उत्थितैः ताम्रैः अन्तेषु अपि च पाण्डुभिः स्निग्धैः अभ्रपटच्छेदैः बद्धव्रणमिव अम्बरं मन्दमारुति निश्वासं सन्ध्याचन्दनरञ्जितम् पाण्डुजलदं भाति कामातुरमिव अम्बरम् एषा धर्मपरिक्लिष्टा नववारी परिप्लुता सीतेव शोकसन्तप्ता महीबाष्पं विमुञ्चति मेघ उदरविनिर्मुक्ताः कर्पूरदलशीतलाः शक्यम् अञ्जलिभिः पातुं वाताः केतकगन्धिनः एष पुल्ल अर्जुनः शैलः केतकैः अभिवासितः सुग्रीव इव शान्त हरिः धाराभिः अभिषिच्यते मेघकृष्ण अजिनधरा दारायज्ञ उपवीतिनः मारुत आपूरितगुहाः प्रअदीता इव पर्वताः कशाभिः इव हैमीभिः विद्युद्भिः अभिताडितम् अन्तस्थनितनिर्घोषं सवेदनम् इव अम्बरं नीलमेघ आश्रिता विद्युत् स्फुरन्ती प्रतिभाति मे स्फुरन्ती रावणस्य अङ्के वैदेही इव तपस्विनी इमाः ता मन्मथवतां हिताः प्रतिहता दिशः अनुलिप्ता इव गणैः नष्टग्रहनिशाकराः क्वचित् बाष्प अभिसमृद्धान् वर्ष आगम समुत्सुकान् कुटजान् पश्य सौमित्रे वर्षा आगम समुत्सुकान् कुटजान् पश्य सौमित्रे पुष्पितान् गिरिसानुषु मम शोकाभिभूतस्य कामसन्दीपनास्थितान् रजप्रशान्तं स हिमो अद्य वायुः निदागदोषप्रसराः प्रशान्ताः स्थिता हि यात्रा वसुधाधिपाना प्रवासिनः यान्ति नराः स्वदेशान् सम्प्रस्थिता मानसवासलुब्धाः प्रियान्विताः सम्प्रति चक्रवाकाः अभीक्ष्णवर्ष उदक विच्छतेषु यानानि मार्गेषु न सम्पतन्ति क्वचित् प्रकाशं क्वचित् अप्रकाशं नभः प्रकीर्ण अम्बुदरं बिभाति क्वचित् पर्वतसन्निरुद्धं रूपं यथा शान्तमहार्णवस्य व्यामिश्रितं सर्जकदम्बपुष्पैः नवं जलं पर्वतधातुताम्रं मयूरकेकाभिः अनुप्रयातं शैलापगाः शीघ्रतरं वहन्ति रसाकुलं षट्पदसन्निकाशं प्रभुज्यते जम्बुफलं प्रकामम् अनेकवर्णं पवन अवधूतं भूमौ पतति आम्रफलं विपक्वं विद्युत्पताकाः बलाकमालाः शैलेन्द्रकूट आकृतिसन्निकाशाः गर्जन्ति मेघाः समुदीर्णनादाः मत्था गजेन्द्रा इव संयुगस्थाः वर्षा उदक आप्यायितशाद्वलानि प्रवृत्तनृत्योत्सवबर्हिणानि वनानि निर्वृष्टबलाहकानि पश्य अपराह्नेषु आधिकं बिभान्ति समुद्वहन्तः सलिलातिभारं बलाकिनः वारिधराः नदन्तः महत्सु शृङ्गेषु महीधराणां विश्रम्य पुनः प्रयान्ति मेघ अभिकामा परिसम्पतन्ति सम्मोदिता भाति बलाकपङ्क्तिः वात अवधूताः वरपौण्डरीकी लम्बा इव माला रुचिर अम्बरस्य भालेन्द्रगोप अन्तरचित्रितेन बिभाति भूमिः नवशाद्वलेन गात्र अनुपृक्तेन शुकप्रभेण नारीव लाक्षा उच्छित
कम्बलेन निद्राशनैः केशवमभ्युपैति धृतं नदीसागरमभ्युपैति हृष्टाः बलाकाः गणमभ्युपैति कान्ताः सकामा प्रियमनु अभ्युपैति जातावनान्ताः सुप्रनृत्ता जाताः कदम्बाः स कदम्बशाखाः जाता वृषा गोषु समानकामा जाता मही सस्यवन अभिरामा वहन्ति वर्षन्ति नदन्ति भान्ति ध्यायन्ति नृत्यन्ति आश्वसन्ति नद्यः गणाः मत्तगजा वनान्ताः प्रियाविहीनाः शिखिनः प्लवङ्गमाः प्रहर्षिताः केतकि पुष्पगन्धम् आघ्राय मत्ताः वननिर्जरेषु प्रपातशब्द आकुलिता गजेन्द्राः सार्धं मयूरैः स मदा नदन्ति धारानिपातैः अभिहन्यमानाः कदम्बशाखासो विलम्बमानाः क्षणार्जितं पुष्परस अवगाढं शनैः मदं षट्शरणाः त्यजन्ति अङ्गारचूर्णोत्करसन्निकाशैः फलैः सुपर्याप्तरसैः समृद्धैः जम्बूद्रुमाणां प्रबिभान्ति शाखाः निपीयमाना इव षट्पद ओगैः तडित्पताकाभिः अलङ्कृतानाम् उदीर्णगम्भीरमहारवाणाम् अभिविभान्ति रूपाणि बलाहकानां रणोत्सुकानाम् इव वारणानां मार्गानुगः शैलवनानुसारी सम्प्रस्थितः मेघरवं निशम्य युद्धाभिकामः प्रतिनादशङ्की मत्तः गजेन्द्रः प्रतिसन्निवृत्तः क्वचित् प्रगीता इव षट्पद ओगैः क्वचित् प्रनृत्ता इव नीलकण्ठैः क्वचित् प्रमत्ता इव वारणेन्द्रैः विभान्ति अनेक आश्रयिणः वनान्ताः कदम्ब सर्ज अर्जुन कन्दल आड्याः वनान्तभूमिः मधुरवारिपूर्णाः मयूरमत्त अभिरुथ प्रवृत्तैः आभानभूमिप्रतिमा विभाति मुक्ता समाभं सलिलं पतद्वै सुनिर्मलं पत्रपुटेषु लग्नं हृष्टा विवर्णच्छदना विहङ्गाः सुरेन्द्रदत्तं त्रिषिताः पिबन्ति षट्पाद तन्त्री मधुर अभिधानं प्लवङ्गम उदीरित कण्ठताळम् आविष्कृतं मेघमृदङ्गनादैः वनेषु सङ्गीतम् इव प्रवृत्तं क्वचित् प्रानृत्तैः क्वचित् उन्नदद्भिः क्वचित् च वृक्षाग्र निषण्णकायैः व्यालम्बबर्हाभरणैः मयूरैः वनेषु सङ्गीतमिव प्रवृत्तं स्वनैः गणानां प्लवगाः प्रबुद्धाः विहाय निद्रां चिरसन्निरुद्धाम् अनेकरूप आकृति वर्णनादाः नव अम्बुदारा अभिहता नदन्ति नद्यः उद्वाहित चक्रवाकाः तटानि शीर्णानि अपवाहयित्वा धृप्ताः नवप्रावृतपूर्णभोगाः धृतं स्वभर्तारम् उपयान्ति नीलेषु नीला नववारिपूर्णाः मेघेषु मेघाः प्रतिभान्ति सक्ताः दवाग्निदग्धेषु दवाग्निदग्धाः शैलेषु शैला इव बद्धमूलाः प्रमत्तसन्नादितबर्हिणानि सशक्रगोपा आकुल शाद्वलानि चरन्ति नीप अर्जुनवासितानि गजाः सुरम्याणि वनान्तराणि नव अम्बुदारा हतकेसराणि धृतं परित्यज्य सरोरुहाणि कदम्बपुष्पाणि सकेसराणि नवानि हृष्टाः भ्रमराः पिबन्ति मत्ता गजेन्द्रा मुदिता गवेन्द्राः वनेषु विक्रान्ततरा मृगेन्द्राः रम्या नगेन्द्राः निवृत्ता नरेन्द्राः प्रकीडितः वारिधरैः सुरेन्द्रः मेघाः समुद्भूत समुद्रनादाः महाजल ओगैः गगन अवलम्बाः नदीः तटाकानि सरांसि वापीः महीं च कृष्णाम् अपवाहयन्ति वर्षप्रवेगा विपुलाः पतन्ति प्रवान्ति वाताः समुदीर्णवेगाः प्रनष्टकूलाः प्रवहन्ति शीघ्रं नद्यः जलं विप्रतिपन्नमार्गाः नरैः नरेन्द्राः इव पर्वतेन्द्राः सुरेन्द्रदत्तैः पवन
उपनीतैः घन अम्बुकुम्भैः अभिषिच्यमानाः रूपं श्रियं स्वामिव दर्शयन्ति घन उपगूटं गगनं न तारा न भास्करः दर्शनम् अभ्युपैति नवैः जलवोगैः धरणी वितृप्ता तमो विलिप्ता न दिशप्रकाशाः महान्तिकूटानि महीधराणां दारा विदौत्तानि अधिकं विभान्ति महाप्रमाणैः विपुलैः प्रपातैः मुक्ताकलापैः इव लम्बमानैः शैलोफलप्रस्खलमानवेगाः शैलोत्थमानां विपुलाः प्रपाताः गुहासु सन्नादितबर्हिणासु हारा विकीर्यन्त इव अवभान्ति शीघ्रप्रवेगा विपुलाः प्रपाताः निर्दौतशृङ्ग उपतलाः गिरीणां मुक्ताकलापप्रतिमाः पतन्तः महागुह उत्सङ्गतलैः द्रियन्ते सुरत अमर्दविच्छिन्नाः स्वर्गस्त्रीहारमौक्तिकाः पतन्ति च अतुलादिक्षो दोतोयधाराः समन्ततः विलीयमानैः विहगैः निमीलद्भिः च पङ्कजैः विकसन्त्या च मालत्या गतो अस्तं न्यायते रविः वृता यात्रा नरेन्द्राणां सेनापत्येव वर्तते वैराणी चैव मार्गाश्च सलिलेन समीकृताः मासी प्रौष्ठपदे ब्राह्मणानां विवक्षता अयम् अध्याय समयः सामगान उपस्थितः विवृत्तकर्म आयतनः नूनं सञ्चयः आषाढीम् अभ्युपगतः भरतः कोसलाधिपः नूनम् अपूर्यमाणायाः सरैव वर्धते रयः मां समीक्ष्य सम् आयान्तम् अयोध्यायाः इव स्वनः इमाः स्फीतगुणाः वर्षाः सुग्रीवः सुखम् अश्नुते विजित अरिः स दारश्च राज्ये महति च स्थितः अहं तु हृतदारश्च राज्याच्च महतश्च्युतः नदीकूलम् इव क्लिन्नम् अवसीदामि लक्ष्मण शोकश्च मम विस्तीर्णः वर्षाश्च वृषदुर्गमाः रावणश्च महान् शत्रुः अपारः प्रतिभाति मे अयात्रां चैव दृष्ट्वा इमां मार्गांश्च वृषदुर्गमान् प्रणते चैव सुग्रीवे न मया किञ्चित् ईरितम् अपि चापि परिक्लिष्टं चिराद्दारैः समागतम् आत्मकार्यगरीयस्त्वात् वक्तुं न इच्छामि वानरं स्वयमेव हि विश्रम्य ज्ञात्वा कालमुपागतम् उपकारं च सुग्रीवः वेत्स्यते न अत्र संशयः तस्मात् कालप्रतीक्षो अहं स्थितो अस्मि शुभलक्षण सुग्रीवस्य नदीनां च प्रसादम् अभिकाङ्क्षयन् उपकारेण वीरो हि प्रतीकारेण युज्यते अकृतज्ञः अप्रतिकृतः हन्ति सत्त्ववतां मनः अत एव मुक्तः प्रणिधाय लक्ष्मणः कृत अञ्जलिः तत्प्रतिपूज्य भाषितम् उवाच रामं अभिरामदर्शनं प्रदर्शयन् दर्शनम् आत्मनः शुभं यदुक्तमेतत् तव सर्वमीप्सितं नरेन्द्र कर्ता न चिरात् हरीश्वरः शरत्प्रदीक्षः क्षमतां इमं भवान् जलप्रपातं रिपुनिग्रहे धृतः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 28 सर्गः सीतारामाभ्यां नमः 29 सर्गः समीक्ष्य विमलं व्योम गतविद्युत्बलाहकं सारस आकुलसङ्गुष्ठं रम्यज्योत्स्ना अनुलेपनं समृद्धार्थं च सुग्रीवं मन्दधर्मार्थसङ्ग्रहम् अत्यर्थं च असतां मार्गम् एकान्तगतमानसं निवृत्तकार्यं सिद्धार्थं प्रमदा अभिरतं सदा प्राप्तवन्तम् अभिप्रेतान् सर्वानेव मनोरथान् स्वां च पत्नीम् अभिप्रेतां तारां चापि समीप्सितां विहरन्तम् अहोरात्रं कृतार्थं विगतज्वरं क्रीडन्तम् इव देवेशं गन्धर्व अप्सरसां गणैः मन्त्रिषु न्यस्तकार्यं च मन्त्रिणाम् अनवेक्षकम् अच्छिन्नराजसन्देहं कामवृत्तम् इव स्थितं निश्चितार्थः अर्थतत्त्वज्ञः कालधर्मविशेषवित् प्रसाद्य वाक्यैः विविधैः हेतुमद्भिः मनोरमैः वाक्यविद्वाक्यतत्त्वज्ञं हरीशं मारुतात्मजः हितं तथ्यं च पथ्यं च सामधर्मार्थनीतिमत् प्रणयप्रीतिसंयुक्तं विश्वासकृतनिश्चयं हरीश्वरम् उपागम्य हनुमान् वाक्यमब्रवीत् राज्यं प्राप्तं यशश्चैव
श्रीः अभिवर्धिता मित्राणां सङ्ग्रहः शेषः तद्भवान् कर्तुमर्हति यो हि मित्रेषु कालज्ञः सततं साधु वर्तते तस्य राज्यं च कीर्तिश्च प्रतापश्चापि वर्धते यस्य कोशश्च दण्डश्च मित्राणि आत्मा च भूमिभः समानि एतानि सर्वाणि स राज्यं महदश्नुते तद्भवान् वृत्तसम्पन्नः स्थितः पति निरत्यये मित्रार्थम् अभिनीतार्थं यथावत् कर्तुमर्हति सन्त्यज्य सर्वकर्माणि मित्रार्थे यो न वर्तते सम्भ्रमात् विकृत उत्साहः सः अनर्थैः न अवरुध्यते यो हि कालव्यतीतेषु मित्रकार्येषु वर्तते स कृत्वा महतो अपि अर्थात् न मित्रार्थेन युज्यते तदिदं मित्रकार्यं नः काल अतीतं अरिन्दम क्रियतां राघवस्य एतत् वैदेह्याः परिमार्गणं न च कालमतीतं ते निवेदयति कालवित् त्वरमाणो अपि स प्राज्ञः तव राजन्वशानुगः कुलस्य हेतुः स्वीतस्य दीर्घबन्धुश्च राघवः अप्रमेयप्रभावश्च स्वयं च अप्रतिमो गुणैः तस्य त्वं कुरु वैकार्यं पूर्वं तेन कृतं तव हरीश्वर कपिश्रेष्ठान् आज्ञापयितुम् अर्हसि न हि तावद् भवेत् कालः व्यतीतश्च ओदनात् ऋते चोदितस्य हि कार्यस्य भवेत् कालव्यतिक्रमः अकर्तुः अपि कार्यस्य भवान् कर्ता हरीश्वर किं पुनः प्रतिकर्तुः ते राज्येन च वदेन च शक्तिमान् अतिविक्रान्तः वानरऋक्षगणेश्वर कर्तुं दाशरथेः प्रीतिम् आज्ञायां किं नु सज्जसे कामं खलु शरैः शक्तः सुरासुरं महा उरगान् वशे दाशरथिः कर्तुं त्वत्प्रतिज्ञाम् अवेक्षते प्रणयत्याग अविशङ्केन कृतं तेन महत्प्रियं तस्य मार्गां वैदेहीं पृथिव्याम् अपि च अम्बरे देवदानवगन्धर्वाः असुराः समरुद्गणाः न च यक्षा भयं तस्य कुर्युः किमिव राक्षसाः तदा एवं शक्तियुक्तस्य पूर्वं प्रतिकृतः तथा रामस्य अर्हसि पिङ्गेश कर्तुं सर्वात्मना प्रियं न अधस्तात् अवनौ न अप्सु गतिः न उपरि च अम्बरे कस्यचित् सज्जते अस्माकं कपीश्वर तव आज्ञया तद् आज्ञापय कः किं ते कुतः वापि व्यवस्यतु हरयः हि अप्रदृश्यास्ते सन्ति कोटि अग्रतो अनग तस्य तद्वचनं श्रुत्वा काले साधुनिरूपितं सुग्रीवः सत्त्वसम्पन्नः चकारमतिमुत्तमां सन्दिदेश अतिमतिमान् नीलं नित्यकृत उद्यमं दिक्षु सर्वासु सर्वेषां सैन्यान् सैन्यानाम् उपसंग्रहे यथा सेना समग्रामे यूतपालाश्च सर्वशः समागच्छन्ति असङ्गेन सेना अग्रयेण तथा कुरु ये तु अन्तपालाः प्लवगाः शीघ्राः व्यवसायिनः सम् आनयन्तु ते शीघ्रं त्वरिताः शासनात् मम स्वयं च अनन्तरं कार्यं भवानेव अनुपश्यतु त्रिपञ्चरात्रात् ऊर्वं यः प्राप्नुयादिह वानरः तस्य प्राण अन्तिकः दण्डः न अत्र कार्या विचारणा हरिं च वृद्धानुपयातु स अङ्गदः भवान् मम आज्ञाम् अधिकृत्य निश्चितम् इति व्यवस्थां हरिपुङ्गवेश्वरः विधाय वेश्म प्रविवेश वीर्यवान् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 39 सर्गः सीतारामाभ्यां नमः 30 सर्गः गुहं प्रविष्टे सुग्रीवे विमुक्ते गगने गणैः वर्षरात्रे स्थितः रामः कामशोकापि पीडितः पाण्डुरं गगनं दृष्ट्वा विमलं चन्द्रमण्डलं शारदीं रजनीं चैव दृष्ट्वा ज्योत्स्ना अनुलेपनां कामवृत्तं च सुग्रीवं नष्टां च जनकात्मजां दृष्ट्वा कालमतीतं च मुमोह परम आतुरः स तु सज्ञामुपागम्य मुहूर्तात्मतिमान् नृपः मनस्थाम् अपि वैदेहीं चिन्तयामास राघवः दृष्ट्वा च विमलं व्योम गत विद्युत् बलाहकं सारस
अरावसङ्गुष्ठं विललाप आर्तया गिरा आसीनः पर्वतस्य अग्रे हेमधातु विभूषिते शारदं गगनं दृष्ट्वा जगाम मनसा प्रियां सारस अरावसन्नादैः सारस अरावनादिनी यो आश्रमे रमते बाला सा अद्य मे रमते कथं पुष्पितांश्च आसनान् दृष्ट्वा काञ्चनानिव निर्मलान् कथं सा रमते बाला पश्यन्ति माम् अपश्यति या पुरा कलहंसानां कलेन कलभाषिणी बुध्यते चारु सर्वाङ्गी सा अद्य मे रमते कथं निस्वनं चक्रवाकानां निशम्य सहचारिणां पुण्डरीकविशालाक्षी कथमेषा भविष्यति सरांसि सरितः वापीः काननानि वनानि च तां विना मृगशावाचीं चरन् न अद्य सुखं लभे अपि तां मद्वियोगाच्च सौकुमार्याच्च भामिनीं सुदूरं पीडयेत् कामः शरद्गुणनिरन्तरः एवमादीनरश्रेष्ठः विललाप नृपात्मजः विहङ्ग इव सारङ्गः सलिलं त्रिदशेश्वरात् ततश्चूर्यरम्येषु फलार्ति गिरिसानुषु ददश पर्युपावृत्तः लक्ष्मणः अग्रजम् स चिन्तया दुस्सहया परीतं विसज्ञमेकं विजने मनस्वी भ्रातुर्विषादा त्वरितः अतिदीनः समीक्ष्य सौमित्रिः उवाच दीनं किमार्यकामस्य वशङ्गतेन किम् आत्मपौरुषस्य पराभवेन अयं क्रिया संह्रियते समाधिः किमत्र योगेन निवर्ततेन क्रियाभियोगं मनसप्रसादं समाधियोगानुगतं च कालं सकाय सामर्थ्यम् अधीनसत्त्वः स्वकर्महेतुं च कुरुष्वतात न जानकी मानववंशनाथ त्वया सनाथा सुलभा परेण न च अग्निचूडां ज्वलितामुपेत्य न दह्यते वीरवरार्ह क्वचित् स लक्षणं लक्ष्मणम् अप्रदृश्यं स्वभावजं वाक्यमुवाच रामः हितं च पत्यं च नयप्रसक्तं स सामधर्म अर्थसमाहितं च निस्संशयं कार्यमवेक्षितव्यं क्रियाविशेषः अपि अनुवर्तितव्यः न तु प्रवृद्धस्य दुरासदस्य कुमारवीर्यस्य फलं च चिन्त्यम् अथ पद्मफलाशाचीं मैथिलीम् अनुचिन्तयन् उवाच लक्ष्मणं रामः मुखेन परिशुष्यता तर्पयित्वा सहस्राक्षः सलिलेन सुन्दरां निर्वर्तयित्वा सस्यानि कृतकर्मा व्यवस्थितः दीर्घगम्भीरनिर्घोषाः शैलद्रुमपुरोगमाः विसृज्य सलिलं वेगाः परिशान्ता नृपात्मज नील उत्पलदलश्यामाः श्यामी कृत्वा दिशो दश विमदा इव मातङ्गाः शान्तवेगाः पयोदराः जलगर्भा महावेगाः कुटज अर्जुनगन्धिनः चरित्वा विरताः सौम्य वृष्टिवाताः समुद्यताः घनानां वारणानां च मयूराणां च लक्ष्मणनादः प्रस्रवणानां च प्रशान्तः सहसा अनग अभिवृष्टा महामेघैः निर्मलाः चित्रमसानवः अनुलिप्ता इव आभान्ति गिरयः चन्द्ररश्मिभिः शाखासु सप्तच्छतपादपानां प्रभासु तारा अर्कनिशाकराणां लीलासु चैव उत्तमवारणानां श्रियं विभज्य अद्य शरत्प्रवृत्ता सम्प्रति अनेक आश्रयचित्रशोभा लक्ष्मीः शरत्कालगुणोपपन्ना सूर्य अग्रहस्तप्रतिबोधितेषु पद्माकरेषु अभ्यधिकं विभाति सप्तच्छदानां कुसुमोपगन्धि षट्पादवृन्दैः अनुगीयमानः मत्तद्वीपानां पवन अनुसारि दर्पं विनेश्यन् अधिकं विभाति अभ्यागतैश्चारुविशालपक्षैः स्मरप्रियैः पद्मरजो अवकीर्णैः महानदीनां पुलिन उपयातैः क्रीडन्ति हंसाः सकचक्रवाकैः मदप्रगल्भेषु च वारणेषु गवां समूहेषु च दर्पितेषु प्रसन्नतोयासु च निम्नगासु विभाति लक्ष्मीः बहुधा विभक्ता नभः समीक्ष्य अम्बुदरैः विमुक्तबर्हाभरणवनेषु प्रियासु अरक्ता विनिवृत्तशोभा गत उत्सवा ज्ञानपरा मयूराः मनोज्ञगन्धैः प्रियकैः अनल्पैः पुष्प अतिभार अवनत अग्रशाखैः सुवर्णगौरैः नयन अभिरामैः उद्योतितान् इव वन अन्तराणि अन्वितानां नलिनी प्रियाणां वने प्रियाणां कुसुमोद्गतानां
मदोत्कटानां मदलालसानां गजोत्तमानां गतयः अद्य मन्दाः व्यक्तं नभः शस्त्रविदौतवर्णं कुशप्रवाहानि नदीजलानि कल्हारशीताः पवनाः प्रवान्ति तमो विमुक्ताश्च प्रकाशाः सूर्य आतप क्रामणनष्टपङ्खा भूमिः चिर उद्घाटित सान्द्ररेणुः अन्योन्यवैरेण समायुतानाम् उद्योगकालः अद्य नराधिपानां शरद्गुण आप्यायित रूपशोभाः प्रहर्षिताः पांसु समुत्थित अङ्गाः मदोत्कटाः सम्प्रति युद्धलुब्धाः वृषाः गवां मध्यगता नदन्ति स मन्मथा तीव्रतर अनुरागाः कुलान्विताः मन्दगतिः करेणुः मदान्वितं सम्परिवार्य यान्तं वनेषु भर्तारम् अनुप्रयाति त्यक्त्वा वराणि आत्मविभूषितानि बर्हाणि तीरोपगता नदीनां निर्बत्स्यमाना इव सारसौगैः प्रयान्ति दीनाः विमना मयूराः वित्रास्य कारण्डव चक्रवाखान् महारवैः भिन्नकटागजेन्द्राः सरस्सु बद्ध अम्बुजभूषणेषु विक्षोभ्य जलं पिबन्ति व्यपेतपङ्कासु स वालुकासु प्रसन्नतोयासु स गोकुलासु स सारस अराव विनादितासु नदीषु हंसाः निपतन्ति हृष्टाः नदीगणप्रस्रवण उदकानाम् अतिप्रवृद्ध अनिलबर्हिणानां प्लवङ्गमानां च गत उत्सवानां ध्रुवं रवाः सम्प्रति सम्प्रनष्टाः अनेकवर्णाः सुविनष्टकायाः नवबुदितेषु अम्बुदरेषु नष्टाः क्षुधार्तिताः घोरविषाः बिलेभ्यः चिर उषिताः विप्रसरन्ति सर्पाः चन्द्र करस्पर्श हर्षोन्मीलित तारकाः अहो राघवती सन्ध्या जहाति स्वयं अम्बरं रात्रिः शशाङ्क उदित सौम्यवक्त्रा तारागण उन्मीलित चारुनेत्रा ज्योत्स्नां शुक प्रावरणा विभाति नारीव शुक्ल अंशुक संवृत अंगी विपक्वशाली प्रसवानि भुक्त्वा प्रहर्षिता सारस चारुपङ्क्तिः नभस्समाक्रामति शीघ्रवेगाः वाता अवधूता ग्रथितेव माला सुप्त एकहंसं कुमुदैः उपेतं महाह्रदस्थं सलिलं विभाति घनैः विमुक्तं निशिपूर्णचन्द्रं तारागण आकीर्णम् इव अन्तरिक्षं प्रकीर्णहंसाकुलमेकलानां प्रबुद्धपद्म उत्फलमालिनीनां वापी उत्तमानाम् अधिका अद्य लक्ष्मीः वराङ्कनानाम् इव भूषितानां वेणुस्वर व्यञ्जित तूर्यमिश्रः प्रत्यूषकाले अनिलसम्प्रवृत्तः सम्मूर्छितः घर्घरघोषवृषाणाम् अन्योन्यम् आपूरयतीव शब्दः नवैः नदीनां कुसुमप्रकाशैः व्याधूयमानैः मृदुमारुतेन दौत अमलक्षौमपटप्रकाशैः कूलानि काशैः उपशोभितानि वनप्रचण्डा मधुपान शौण्डाः प्रियान्विताः षट्चरणाः प्रहृष्टाः वनेषु मत्ताः पवन अनुयात्रां कुर्वन्ति पद्मासन रेणुगौराः जलं प्रसन्नं कुसुमप्रहासं करोञ्जस्वनं शालिवनं विपक्वं मृदुश्च वायुः विमलश्च चन्द्रः शंसन्ति वर्षव्यपनीतकालं मीन उपसन्दर्शितमेखलानां नदीवधूनां गतयो अद्य मन्दाः कान्त उपभुक्त आलसगामिनीनां प्रभातकालेषु इव कामिनीनां सचक्रवाकानि सशैवलानि काशैः दुकूलैः इव संवृतानि सपत्ररेखाणि सरोचनानि वधूमुखानीव नदीमुखानि प्रफुल्लबाण आसनचित्रितेषु प्रहृष्टषट्पादनिकूजितेषु गृहीतचाप उद्यतदण्डचण्डः प्रचण्डचापो अद्य वनेषु कामः लोकं सुवृष्ट्या परितोषयित्वा नदीतटाकानि च पूरयित्वा निष्पन्नसस्यां वसुधां च कृत्वा त्यक्त्वा नभः तोयदराः प्रणष्टाः
दर्शयन्ति शरत्नद्यः पुलिनानि शनैः शनैः नवसङ्गमसव्रीडा जगनानि इव योषितः प्रसन्नसलिलाः सौम्य कुरर अभिविनादिताः चक्रवाकगणाकीर्णाः विभान्ति सलिलाशयाः अन्योन्यबद्धवैराणां जिगीषूणां नृपात्मज उद्योगसमयः सौम्य पार्थिवानामुपस्थितः इयं सा प्रथमा यात्रा पार्थिवानां नृपात्मज न च पश्यामि सुग्रीवम् उद्योगं च तथाविधम् असनाः सप्तवर्णा पर्णाश्च कोविदाराश्च पुष्पिताः दृश्यन्ते बन्धुजीवाश्च श्यामाश्च गिरिसानुषु हंससारस चक्राक्वैः कुररैश्च समन्ततः पुलिनानि अवकीर्णानि नदीनां पश्य लक्ष्मण चत्वारो वार्षिकामासा गता वर्षशतोपमाः मम शोक अभितप्तस्य तथा सीतामपश्यतः चक्रवाकीव भर्तारं पृष्ठतो अनुगता वनं विषमं दण्डकारण्यम् उद्यानम् इव च अङ्गना प्रियाविहीने दुःखार्थे कृतराज्ये विवासिते कृपां च न कुरुते राजा सुग्रीवः मयि लक्ष्मण अनाथः कृतराज्यो अहं रावणेन च दर्शितः धीरः दूरग्रहः कामी मां चैव शरणं गतः इत्येतैः कारणैः सौम्य सुग्रीवस्य दुरात्मनः अहं वानरराजस्य परिभूतः परन्तपः सकालं परिसङ्ख्याय सीताया परिमार्गणे कृतार्थः समयं कृत्वा दुर्मतिः न अवबुध्यते स किष्किन्धां प्रविश्य त्वं ब्रूहि वानरपुङ्गवं मूर्खं ग्राम्यसुखे सक्तं सुग्रीवं वचनात्मम अर्थानामुपपन्नानां पूर्वं चापि उपकारिणाम् आशां संश्रुत्य योहन्ति स लोके पुरुष अधमः शुभं वा यदि वा पापं योगी वाक्यमुदीरतं सत्येन परिगृह्णाति स वीरः पुरुषोत्तमः कृतार्थाः हि अकृतार्थानां मित्राणां न भवन्ति ये तान् वृथान् अपि क्रव्यादाः कृतघ्नान् न उपभुञ्जते नूनं काञ्चन पृष्ठस्य विकृष्टस्य मयारणे द्रष्टुम् इच्छसि चापस्य रूपं विद्युद्गणोपमं घोरं जातलनिर्घोषं क्रुद्धस्य मम संयुगे निर्घोषमिव वज्रस्य पुनः संश्रोतुमिच्छसि कामम् एवं गते अपि अस्य परिज्ञाते पराक्रमे त्वत्सहायस्य मे वीर न चिन्ता स्यात् नृपात्मज यदर्थम् अयम् आरम्भः कृतः परपुरञ्जय समयं न अभिजानाति कृतार्थः प्लवगेश्वरः वर्षाः समयकालं तु प्रतिज्ञाय हरीश्वरः व्यतीताश्चतुरो मासान् विहरन् न अवबुध्यते स अमात्य परिषत् क्रीडन् पानमेव उपसेवते शोकादीनेषु न अस्मासु सुग्रीवः कुरुते दयाम् उच्यतां गच्छ सुग्रीवः त्वया वीर महाबल मम रोषस्य यद्रूपं ब्रूयाच्च येनम् इदं वचः न स संकुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीव मा वालिपतम् अन्वगाः एक एव रणे वाली शरेण निहतो मया त्वां तु सत्याद् अतिक्रान्तं हनिष्यामि स बान्धवं यदेवं विहिते कार्ये यद् हितं पुरुषर्षभ तत्तद् ब्रूहि नरश्रेष्ठ त्वरकाल व्यतिक्रमः कुरुष्व सत्यं मम वानरेश्वर प्रतिश्रुतं धर्ममेव अवेच्य शाश्वतं मावालिनं प्रेतगतः यमक्षये त्वम् अद्य पश्येहे मम चोदितः शरैः स पूर्वजं तीव्रविवृद्धकोपं लालभ्यमानं प्रसमीक्ष्यति दीनं चकार तीव्रां मतिमुग्रतेजा हरीश्वरे मानववंशवर्धनः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 30 सर्गः सीतारामाभ्यां नमः।